श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। मूनावद् अध्यायं 37வது श्लोकम्। देव्युवाच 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 गर्ज गर्ज क्षणं मूढ गर्ज गर्ज क्षणं मूढ गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम्। मधु यावत् पिबाम्यहम् मधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव मया त्वयि हतेऽत्रैव मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। गर्जिष्यन्त्याशु देवताः गर्जिष्यन्त्याशु देवताः गर्ज गर्ज क्षणं मूढ गर्ज गर्ज क्षणं मूढ गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम्। मधु यावत् पिबाम्यहम् मधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव मया त्वयि हतेऽत्रैव मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। गर्जिष्यन्त्याशु देवताः गर्जिष्यन्त्याशु देवताः गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम्। गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम्। गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम्। मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच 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 एवमुक्त्वा समुत्पत्य एवमुक्त्वा समुत्पत्य
एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् सारूढा तं महासुरम् सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च पातेनाक्रम्य घण्टे च पातेनाग्रम्य घण्टे च शूलेनैनमताडयत् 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 एवमुक्त्वा समुत्पत्य एवमुक्त्वा समुत्पत्य एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् सारूढा तं महासुरम् सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च पादेनाग्रम्य घण्टे च कण्ठे च पादे क- घण्टे च पादेनाग्रम्य घण्टे च அந்த இடத்துல கண்டே च இல்ல கண்டே கண்டம் कण्ठे च पादेनाग्रम्य कण्ठे च शूलेनैनमताडयत् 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 एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् पादेनाग्रम्य कण्ठे च शूलेनैनमताडयत् एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाग्रम्य कण्ठे च शूलेनैनमताडयत् एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाग्रम्य कण्ठे च शूलेनैनमताडयत् ततस्तोऽपि पदाक्रान्तः ततः सोऽपि पथाग्रान्तः ततः सोऽपि पथाग्रान्तः तया निजमुखात् तदा तया निजमुखात् तदा तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीत् अर्धनिष्क्रान्त एवासीत् अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः देव्या वीर्येण संवृतः देव्या वीर्येण संवृतः ततः सोऽपि पदाक्रान्तः ततः सोऽपि पदाग्रान्तः ततः सोऽपि पदाग्रान्तः तया निजमुखात् तदा तया निजमुखात् तदा तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीत्
अर्धनिष्क्रान्त एवासीत् अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः देव्या वीर्येण संवृतः देव्या वीर्येण संवृतः ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः ततस्तोऽपि पदाक्रान्तस्तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ अर्धनिष्क्रान्त एवासौ अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः युध्यमानो महासुरः युध्यमानो महासुरः तया महासिना देव्या तया महासिना देव्या तया महासिना देव्या शिरश्छित्त्वा निपातितः शिरश्चित्वा निपातितः शिरश्चित्वा निपातितः अर्धनिष्क्रान्त एवासौ अर्धनिष्क्रान्त एवासौ अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः युध्यमानो महासुरः युध्यमानो महासुरः तया महासिना देव्या तया महासिना देव्या तया महासिना देव्या शिरश्छित्त्वा निपातितः शिरश्चित्वा निपातितः शिरश्चित्वा निपातितः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः
तया महासिना देव्या शिरश्चित्वा निपातितः तया महासिना देव्या शिरश्चित्वा निपातितः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः तया महासिना देव्या शिरश्चित्वा निपातितः तया महासिना देव्या शिरश्चित्वा निपातितः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहाकृतं सर्वं ततो आहाकृतं सर्वं दैत्यसैन्यं ननाशतत् दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः प्रहर्षं च परं जग्मुः सकला देवतागणाः सकला देवतागणाः ततो हाहाकृतं सर्वं ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः प्रहर्षं च परं जग्मुः सकला देवतागणाः सकला देवतागणाः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः प्रहर्षं च परं जग्मुः सकला देवतागणाः प्रहर्षं च परं जग्मुः सकला देवतागणाः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः प्रहर्षं च परं जग्मुः सकला देवतागणाः
प्रहर्षञ्च परं जग्मुः सकला देवतागणाः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षं च परं जग्मुः सकला देवतागणाः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षञ्च परं जग्मुः सकला देवतागणाः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत् प्रहर्षञ्च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं दुष्टुवुस्तां सुरा देवीं दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः सह दिव्यैर्महर्षिभिः सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयः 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 ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः तुष्टुवुस्तां सुरा देवीं दुष्टुवुस्तां सुरा देवीं दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः सह दिव्यैर्महर्षिभिः सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयः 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 ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः दुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरो गणाः இந்த ஸ்லோகங்களை வரிசையா சொல்றேன். தேவ்யுவாச்ச கர்ஜ கர்ஜ க்ஷணம் மூட மது யாவத்
पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः। ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तः तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः। ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाश तत्। प्रहर्षं च परं जग्मुः सकला देवतागणाः। तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः। जगुर्गन्धर्वपतयः ननृतुश्चाप्सरो गणाः। स्वस्ति श्री मार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये तृतीयोऽध्यायः। श्रीजगदम्बार्पणमस्तु। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः।